अथ श्रीदेवी भागवतपुराणान्तर्गत श्रीमङ्गलचण्डिकास्तोत्रम्। महादेव उवाच। रक्ष रक्ष जगन्मातर्देवी मङ्गलचण्डिके, हारिके विपदां राशेर्हर्षमङ्गलकारिके। हर्षमङ्गलदक्षे च हर्षमङ्गलदायिके, शुभे मङ्गलदक्षे च शुभे मङ्गलचण्डिके। मङ्गले मङ्गलाह्रे च सर्वमङ्गलमङ्गले, सदा मङ्गलदे देवी सर्वेषां मङ्गलालये। पूज्ये मङ्गलवादे च मङ्गलाभीष्टदेवते, पूज्ये मङ्गलभूपस्य मनुवंशस्य सन्ततं। मङ्गलाधिष्ठातृदेवी मङ्गलानां च मङ्गले, संसारमङ्गलाधारे मोक्षमङ्गलदायिनी। सारे च मङ्गलाधारे पारे च सर्वकर्मणां, प्रतिमङ्गलवारे च पूज्ये मङ्गलसुखप्रदे। स्तोत्रेणानेन शम्भुश्च स्तुत्वा मङ्गलचण्डिकां, प्रतिमङ्गलवारे च पूजां दत्त्वा गतः शिवः। प्रथमे पूजिता देवी शिवेन सर्वमङ्गला, द्वितीये पूजिता सा च मङ्गलेन ग्रहेण च, तृतीये पूजिता भद्रा मङ्गलेन नृपेण च, चतुर्थे मङ्गले वारे सुन्दरीभिः प्रपूजिता, पञ्चमे मङ्गलाकाङ्क्षी नरैर्मङ्गलचण्डिका, पूजिता प्रतिविश्वेषु विश्वेशपूजिता सदा। ततः सर्वत्र सम्पूज्या बभूव परमेश्वरी, देवैश्च मुनिभिश्चैव मानवैर्मनुभिर्मुने। देव्याश्च मङ्गलस्तोत्रं यः शृणोति समाहितः, तन्मङ्गलं भवेत् तस्य न भवेत् तदमङ्गलं। वर्धते पुत्रपौत्रैश्च मङ्गलं च दिने दिने। श्रीमङ्गलचण्डिकापादारविन्दार्पणमस्तु। स्वस्ति।